नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् पतिने् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा सुनीतिरिदि भर्तुरनादृदासा त्वामेव नित्यमगदिः शरणम् गदाबूद् अङ्गे पिदुः सुरुचिपुत्रकमुत्तमम् तम् दृष्ट्वा ध्रुवः किल सुनीधिसुतोऽधिरोक्ष्यन् दि आचिक्षिबे किल शिशुः सुदराम् सुरुच्या दुःसन्द्यजागलु भवद्विमुखैरसूया तन्मोहिते पितरि पश्यदि दारवश्ये दूरम् दुरुक्तिनिहदः सगदो निजाम्बाम् सा विश्वकर्मगदिसन्दरणाय पुंसाम् ल्पादमेव शरणम् शिशवेशंस आकर्ण्यसोऽपि भवदत्सननिच्छितात्मा मानीरेद्य नगराद् किल पञ्चवर्षः सन्दृष्टनारद मारराद तपसामनुकाननान्दे तादे विषण्णहृदये नगरीम् गतेन श्रीनारदेन परिसान्विदचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन

दर्शन प्रमदभारतरङ्गिदम् तम् द्रुह्याम् निमग्नमिवरोबरसायनेते तुष्टुषमाणमवगम्य कबोलदेशे संस्पृष्टवानसि दरेण तदादरेण तावद्विबोधविमलम् आबाशदास्त्वमवगम्यथदीयभावम् राज्यम् चिरम् समनुभूय भजस्व भूयः सर्वोत्तरम् ध्रुवपदम् वृनिवृत्तिहीनम् इत्युचुषि त्वयि गदे ध्रुवनन्दनोऽसौ आनन्दिदागिलजनो न खरीमुपेदखरेमे चिरम्भवदनुग्रह पूर्णकामः तादे गदे च वनमादृदराज्यबारक यक्षेन देवनिहदे पुनरुत्तमेऽस्मिन् यक्षै युद्धनिरदो विरदो मनूक्त्या चान्द्या प्रसन्न हृदयाद् दनदादुपेताद् तुभक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुष नीद मात्रा समम् ध्रुवपदे मुदितोऽयमास्ते एवं सुभृत्यजनपालनलोलदीस्त्वम् वातालयादिव निरुन्धिममामयौघान् नारायणा अखिल गुरो भगवन्नमस्ते हरे कृष्णा गुरुवायुरप्पा नारायणा नारायणा नारायणा